ब्राह्मणेभ्यो नमः पुरुषाय नमः आचार्याः सर्वमुक्तिमाधाय पुण्यावादनम् करुत्वं वयं वृदुः प्रपत्तिः अनुज्ञातः पुण्याः मासयस्य गुम्मात् सदाम् आवः शिवाः सन्तो गन्धाः सुगन्धाः पान्तो सुमनसः सोमनस्य वस्तु अक्षतम् अक्षतं यार्थतं यास्तो अन्वाहार्यः सोमन्हार्यरस्तो दक्षिणाः सुदक्षिणाः पान्तो बहुदेयम् अस्तु विडाले बहुरवनरण्यने बृहस्पति रुद्रामदानि सहं सत्ते स्वदेवास्तु तवादर्शनाभरमाहि ओं सर्वमदवनस्य मधुजनस्य मधुवक्षानि मधुवदस्य मधुवदं देवेभ्यवासमभ्यासनं धैर्याः मनोस्येभ्यस्तम्मादेवा बन्धुरूपारे विदुरो नमदन्दो मनसस्माद्दीयतां समाहितमनसस्मः प्रसुदन्दो भवन्तः प्रसन्ना स्मः पुंसान्दिः अस्तु पुष्टिः अस्तु दुष्टिः अस्तु ऋद्धिः अस्तु अदेघनम् अस्तु आयुष्यम् अस्तु आरोग्यम् अस्तु धनधान्यवृद्धिः अस्तु ब्राह्मणेभ्यः सुखं भवतु ईशान्यप्रहृदे दर्शनरञ्जनमस्तु आग्नेयां यत्पापम् उत्तरदिगतमस्तु उत्तरहरमन्नदिघ्नमस्तु धरोधराभिः वृद्धिः अस्तु सर्वासम्पदाः सन्तु सर्वशोभनम् अस्तु पुण्याः कालवाचदामि पुण्यनक्षत्रं तद्वद्गुरुविरोपीठं यथा वै सूर्यमुखेति अदनक्षत्रं नैर्या तत्र सूर्यास्ते यत्र जगन्नं पश्यते धावत्कुरिविदहारिष्यादि पुण्यां देव गुरुवे पुण्यां भवन्तो ब्रवन्तो पुण्यां स्वस्तिनयुग्रो वृद्धस्रवाः स्वस्तिनः पूषां स्ववेदाः स्वस्तिनस्थाक्षरक्षणेन स्वस्तिना बृहस्पतिर्दधातु गर्भणे सुस्तिः विद्यास्मादयन्वसोमसत्यन्द्रन्दरुद्रदयन्नाहस्तो अनोरादानहरिहान् वृद्धयन्दः स्वन्दीरे वसतु सहस्रवीरार्भिं भवन्दो ब्रवन्दो सर्वं विद्यदार्भिस्मर्धिः अस्तु पुण्यां स्मृद्धिः अस्तु सुखमहरमा अस्तु श्रीमहादेव प्रियदां भवान् श्रीमहावरुणः प्रतिग्रादन्नोहारं कृष्णारसस्यवादिनः सुरभिनौखागरतृणायो प्रतिष्ठावसानवृद्धाननामचरणानश्चरे भवस्पवचनभाजनः उत्तेजनभाजनः तस्मारकभाज्यश्चाजर्वदा आपो जनकदानः भूर्भवस्वः भृणाय नमः शरणाराधने प्रत्वायां भ्रमणमज्जमानस्वाः स्तेजवानतिः अस्मदेवताभ्यो नमः इति भृणासनाय नमो नमः आर्यान् धत्वा शिवाद नमः।